श्री सूर्यमंडलस्तोत्रम् नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यः मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरेर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके बहीयते। श्री आदित्यहृदय स्तोत्रम् आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव
दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः अनुष्टुप् छन्दः श्री सूर्य नारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोगनिवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमुष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसां बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वमर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमुर्वो विन्यसेत् जाह्नवोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयो पादयोस्तु बिभस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। एहि सूर्यसहस्रांशु तेजो राशिः जगत्पते अनुकंपय मां भक्त्या ग्रहाणार्घं दिवाकर। ॐ घृणिः सूर्यादित्य अग्निमीले नमस्तुभ्यं मेषत्तूर्यस्वरूपिणे अग्नयायाहि वीतये त्वं नमस्ते ज्योतिषां सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणां डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कार्यं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनं सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्य कवच स्तोत्रम्
भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु तिमिहरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुने सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुने पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं
यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतीखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरेर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्री आदित्यहृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमुष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसां बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वमर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नवोस्तु गोपतिं न्यस्य शवितारं तु जङ्घयो पादयोस्तु बिभ्रस्वन्तं
गुल्फयोश्च प्रभाकरं सर्वांगेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसां भगमभ्यन्तरे नसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकंपय मां भक्त्या ग्रहाणार्घं दिवाकर ॐ घृणिः सूर्यादित्य अग्निमीले नमस्तुभ्यं मेषत्तूर्यस्वरूपिणे अग्नयायाहि वीतये त्वं नमस्ते ज्योतिषांपते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणां डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कार्यं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनं सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्री सूर्यकवचस्तोत्रम् भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु तिमिहरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुने सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुने पद्मने प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधि विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः
यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतीखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरिर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके बहीयते। श्री आदित्यहृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यति तस्य, सर्वदुःखं च नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरति ध्रुवं, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः,
ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः अनुष्टुप् छन्दः श्री सूर्य नारायणो देवता हरित हयरथम दिवाकरम घृणिरिति बीजम नमो भगवते जिद वैश्वानर जात वेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोग निवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमुष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसां बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वमर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमुर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयो पादयोस्तु बिभ्रस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः एहि सूर्यसहस्रांशु तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घं दिवाकर ॐ घृणिः सूर्यादित्य अग्निमीले नमस्तुभ्यं मेषत्तूर्यस्वरूपिणे अग्नयायाहि वीतये त्वं नमस्ते ज्योतिषाम्पदे सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणां डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कार्यं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्म विपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्ष देवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनं सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यकवचस्तोत्रम् भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु तिमिहरो नाभिं वेदान्तगोचरः
द्युमणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः पातु मे जानुने सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुने पद्मने प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायणशङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनेष्य पूजितं ज्योतिष्य कुर्याद्यहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरेर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति
गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदुपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्री आदित्यहृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमुष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसां बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वमर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमुर्वो विन्यसेत् जाह्नवोस्तु गोपतिं न्यस्य शवितारं तु जङ्घयो पादयोस्तु विभस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः एहि सूर्यसहस्रांशु तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घं दिवाकर ॐ घृणिः सूर्यादित्य
अग्निमीले नमस्तुभ्यमीषत्तूर्यस्वरूपिणे अग्नयायाहि वीतये त्वं नमस्ते ज्योतिषां सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणां डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कार्यं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनं सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यकवचस्तोत्रम् भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु तिमिहरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुने सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुने पद्मने प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं
यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यः मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरिर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके बहीयते। श्री आदित्यहृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति, दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं
घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमुष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसां बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वमर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमुर्वो विन्यसेत् जाह्नवोस्तु गोपतिं न्यस्य शवितारं तु जङ्घयो पादयोस्तु विभस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः एहि सूर्यसहस्रांशु तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घं दिवाकर ॐ घृणिः सूर्यादित्य अग्निमीले नमस्तुभ्यं मेषत्तूर्यस्वरूपिणे अग्नयायाहि वीतये त्वं नमस्ते ज्योतिषाम्पदे सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणां डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कार्यं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनं सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यकवचस्तोत्रम् भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु तिमिहरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुने सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुने पद्मने प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः
अहोरात्रो सदा पातु कर्म साक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यद्योगिनो योगजुषां च सङ्गाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णुरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरेर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा
सूर्यलोके बहीयते। श्री आदित्य हृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यति तस्य, सर्वदुःखं च नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरति ध्रुवं, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः अनुष्टुप् छन्दः श्री सूर्य नारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोगनिवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। अर्कं तु मूर्धनि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमुष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसां बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वमर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् हंसं रुद्रमूर्वो विन्यसेत् जाह्नवोस्तु गोपतिं न्यस्य शवितारं तु जङ्घयो पादयोस्तु बिभ्रस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः एहि सूर्यसहस्रांशु तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घं दिवाकर ॐ घृणिः सूर्यादित्य अग्निमीले नमस्तुभ्यं मेषत्तूर्यस्वरूपिणे अग्नयायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदेव नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमुद्युतिः सप्तास्वरथ संयुक्तो
द्विभुजो भास्करो रविः आदित्यस्य नमस्कार्यं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरमृगेन्द्रं बोधकं पद्मनीनं सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री सूर्यकवचस्तोत्रम्। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कंठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु तिमिहरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुने सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुने पद्मने प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति।